नमस्ते। समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। म्यांमार राष्ट्रे सञ्जाते तीव्रभूकम्पे 5,000,000 जनाः मृताः। भूकम्पमापन उपकरणे 7.1 संख्यायाः तीव्रता रेखीकृता च। हैदराबाद नगरे प्रवर्तमानस्य ताज बंजारा इति 5-नक्षत्र होटल समुच्चयस्य प्रवर्तनं हैदराबाद महानगरसभा निरुन्धति स्म। अतीतवर्षद्वयात् परं 1.43 प्रासादकरः ताज होटल अधिकृतैः न दत्तः। पुनः स्मारयित्वापि अवगणिताश्च। किन्तु महानगरसभायाः अन्वादेशात् आगामिनि दिने करं दत्त्वा एव अधिकारिणः प्रश्नपरिहारः कृतश्च। धन्यवादः।